तेभ्यो नमस्तेस्तु अनो वन्तु ते न मूढयन्ते जतन् विश्वयञ्चतुष्टितसीमाजयत्वे। ॐ नमः शूद्रेभ्यो यतख्यसाम्बात ईशवः तेभ्यां दश प्राचीर्तदक्षिणा दश प्राचीषोदिच उद्धेदुन्नदः तेभ्या नमो अस्तु ते नो अवन्तु ते। नमो मूढन्तु ये तस्मिन्धो यश्चो दुष्टितेषां जम्बूदधिः। ॐ नमस्ते रुद्रेभ्यो ये पृथिव्यां ये सम्मिषवः तेभ्यां दश प्राचीर्धास्य दक्षिणा दश प्राचीर्धासो दिशद्धुरः तेभ्यां नमस्तुस्तेस्तु योर्भोर्वुन्ते न मृद्धे तत्मिश्रञ्चो दुष्टितमेषां जम्बूदधिः। ॐ नमस्ते रुद्रनय ऊत शिवो नमः बाहुभ्यामृतये नमः जाते रुद्रशिवातनुघोरपापाकाशिनी तयात्मानं तमयागिं सन्ताभिकाशिः। ॐ जाग्निशं गिरिसन्तहस्ते विभभ्यस्तवे शिवां गिरि तत्रां कुरु मां हिं पुरुषं जगत्। ॐ शिवेन वचसा त्वयसं यश्चावदामसि यथा न सर्वबीजं दग्भं वत्सुदेह। ॐ अभ्यदश दधिवक्ता प्रथम।